नमस्ते वार्ता संस्कृतं प्रति स्वागतम् यमत्र रश्मि आदौ प्रमुखवार्ताः News headlines brought to you by KMCT Group of Institutions. पाक् आतङ्कदाशृङ्खलया मलप्पुरं जनपदस्थाय पूर्वतनकेन्द्रमन्त्रिणे च बन्धः अस्य ISI बन्धं च प्रकाशयति RVS मणि प्रमाणानि गृहमन्त्रालये लीग् नेता मृतः इत्यतः अधिकांशानां प्रकाशनं नास्ति कापट्यस्य प्रतिरूपं स्यात् सोनिया UPA सर्वकारस्य प्रशासनकाले भारतीय जनतादलनेतॄन् व्याजाभियोगेषु बन्धनाय प्रयत्नमाचरत इस्रत् जहान् अभियोगे अधीनतां कृतवती नरेन्द्रमोदीम् अमित शां च कारागारप्रेषणाय निरदिशत विषयावबोधनमकरोत् उन्नत उद्योगस्थः इति RVS मणि भिन्नं भवति वा पाकिस्तान् इति सन्देहः स्वातन्त्र्यं प्रख्यापयेत् बलूचिस्तान् नूतना पताका देशीयगानं च प्रकाशयेत् पाक् सैन्यं पूर्णनाशनं करोति इति बलूच संघर्षकाराः वार्ताः विस्तरेण पाकिस्तानात् विभक्तो भूत्वा स्वतन्त्रराष्ट्रं स्वयं प्रख्यापितः बलूचिस्तान् देशीयगानं पताकां च प्रख्यापयत् रिपब्लिक् आफ् बलूचिस्तान् नाम्ना प्रसारितप्रस्तावना विषये पाकिस्तान् तूष्णीं पालयति उद्गुर्नतावादं प्रोत्साहयन् राष्ट्रं भवति पाकिस्तान् इति प्रस्तावः प्रकाशयति बलूचिस्तानस्य 85% मेखलायाः नियन्त्रणं नूतन रिपब्लिक् अस्ति इति अवकाशवादं पत्रे उन्नयति रिपब्लिक् आफ् बलूचिस्तान् इति नाम्ना राष्ट्रस्य परामर्शं करोति राष्ट्रस्य देशीयगानं ध्वजं च प्रख्यापितमस्ति मा चुकेन् बलोचानि इति गीतमस्ति देशीयगानमिव परामर्शयति बलोजी भलस् इति नाणकं प्रख्यापितमस्ति प्रदेशस्य सुवर्णताम्रघन्यौ तेषां नियन्त्रणे अस्ति प्रवर्तनक्षमतापूर्ण 50,000 ग्यास् फील्ड् 200,000 अंकार तेषां नियन्त्रणे अस्ति इत्यपि प्रस्तावनायां सूचयति 5 लाख कर्मचारिणा युक्तं शक्तं सैन्यमस्ति तेषां कृते वर्षान्ते स्वतन्त्र बलूचिस्तान् मेखलायां पाकिस्तानस्य सैनिकानां सर्वनाशनं करिष्यति इति प्रस्तावनायां व्यक्तकरोति पाकिस्तान् सैन्ये सेवानिरताः नैके प्रदेशस्थाः निवर्ताः इति विषयः वृत्तान्तसम्बन्धी स्यात् पाकिस्तान् सैन्यं समीपस्थराष्ट्राणां विरुद्धं वैरभावं प्रकटयति आतङ्कतायाः प्रोत्साहनम् अन्त्यं कर्तुं प्रयत्नाः लोकराष्ट्राणां सहकारेण करिष्यति इति प्रस्तावनायाम् अस्ति अस्मिन् विषये पाकिस्तानस्य प्रतिकरणम् इदानीं नागतम् एतावताः कस्यापि राष्ट्रस्य नूतन गणराष्ट्रस्य घोषणा सहितं कोऽपि न घटना आगता इति वृत्तान्तः वार्तादलं जनम् इराने पुनः शक्तम् आक्रमणम् अकरोत् US सेण्ट्रल् कमाण्ड् होर्मुस् सहित इरानस्य तटे व्योमनाविकसेनानां संयुक्तम् आक्रमणं प्रवृत्तं होर्मुसे इरानीय नावाभ्याम् उपरोधं विधाति इति सेण्ट्रल् कमाण्ड् विज्ञापयत् 7 खण्डाः यावत् प्रवृत्ते आक्रमणे युद्धविमानानि लक्ष्यभेदी यन्त्राणि च सैनिकप्रक्रमस्य भागम् अभवन् इरान् राष्ट्रस्य 30 बिलियन् डॉलर् मूल्ययुक्तं क्रिप्टो नाणकव्यवहारं US कोशागारः अवरुद्धयत् IRGC सेनायै वित्तीयसम्मर्दविधानाय भवति अवरोधः केरलं प्रकम्पयन् वृत्तान्तप्रकाशनं करोति केन्द्रगृहक्षेत्रस्य पूर्वतनवरिष्ठोद्योगस्थः जनं दृश्यवाहिनी वार्ताप्रकाशनम् अकरोत् मलप्पुरं जनपदस्थाय मुस्लिं लीग् केन्द्रमन्त्रिणे पाकिस्तानीय उद्गुर्नतावादिभिः बन्धमासीत् हिन्दुत्व उद्गुर्नतेति पदम् आद्यम् उपयोगम् अकरोत् पूर्वतनकेन्द्रगृहमन्त्री शिवराज पाटील् इति RVS मणि व्यक्तयति इस्रत् जहान् अभियोगे सोनिया साक्षात् व्यवहारम् अकरोत् इति च RVS मणि प्रकाशयत् Sonia Gandhi ji, I have already told about the Ishrat Jahan case, how the IG interrogating me and burning me with cigarette used to kept on saying that my director has promised to take Brokali Dadi and Safed Dadi to. So these are all very clear. What else you want? Nobody till date has raised this, talked about them. What were the 2 Pakistanis illegally living in India doing in that car, and what was Ishrat Jahan doing with them, or Pranesh Pillai or Javed Mohammad Sheikh was doing with them.
So that is the biggest giveaway. And don't make no mistake, we have said because of political reasons it was altered to senior political leaders. Otherwise, the original input was to assassinate Narendra Modi ji and Amit Shah ji. When I was being interrogated in the Ishrat Jahan case, the concerned IG said, my director of CBI said, my director has promised madam to put Safed Dadi and Kali Dadi behind bars. The conclusions is for all of you to draw. Who is that madam? Who is the director of CBI who promised? Who is Safed Dadi and who is Kali Dadi? He was from some Mallapuram constituency or somebody. He also supported it more, he was from IUML. So about his role in all these things, you can also do a research on that and you will know a lot of things about it. Using the Home Minister's office. He was not the minister, but he used to throw orders. Home Minister will say, listen to him and fulfill. That's all. Shivraj Patil ji. And thereafter he will throw orders. Digvijay Singh ji and say, find out about Hindu terror, etc. etc. ഭാരത ബ്രിട്ടൻ രാഷ്ട്രയോः ऐतिहासिक स्वतन्त्र वाणिज्य संविधाकरणं प्राबल्यं जातम्. ब्रिटन विपण्यां भारतं विक्रयं कुर्वन् 99% वस्तुभ्यः आयः निवारयिष्यति. ब्रिटन राष्ट्रात् भारतीय विपणिं समागच्छन् वस्तुभ्यः च आयनिवारणं भविष्यति. ഭാരത ബ്രിട്ടൻ നയതന്ത്രബന്ധേ നൂതന പദനിയുക്തി ഭവതി വാണിജ്യ സംവിധാകരണം ദശവർഷാന്തരെ 85% പണ്യാനി ആയരഹിതം ഭൂയാത്. ബ്രിട്ടൻ രാഷ്ട്രാത് അധിവ്യയവാഹനക്രീണായ ആയः ദശാധികശതമാനമാസീത്. ആയः പഞ്ചവർഷാന്തരെ 10% पर्यन्तं न्यूनयति भारतम्. कृषकेभ्यः प्रातिकूल्यता निवारणाय क्षीरमेखला, शाकादयः, सेवाफलं, भक्ष्यतैलं, तण्डुलादि सम्बन्धीनाम् आयन्यूनीकरणं नाचरति भारतम्. 20% वर्तमान समुद्रोत्पन्नानां सुगन्धव्यञ्जनानां च आयनिवारणं केरलाय लाभावाप्तिं वर्धयति. ब्रिटन राष्ट्रात् आनयन् सुरा, चाकलेह, बिस्कडी, कार्यानानि, सौन्दर्यवर्धकवस्तूनि इत्यादिभ्यः भारते शुल्कन्यूनता भविष्यति. भारत ब्रिटन समग्र आर्थिक वाणिज्य संविधा प्राबल्यकरणे भारतीय उत्पन्नेभ्यः आयप्रदानं विना ब्रिटिश विपणिं प्रवेष्टुं शक्यते. सुदीर्घानां परिचर्चानां परं 25-2000 वर्षे जूलै 24 दिनाङ्के भारतं UK राष्ट्रौ संविधाकरणम् अकुरुताम्. वार्तादलं जनम्. पादकन्दुक क्रीडाङ्गणस्य उत्साहः वर्गप्रकोष्ठान् प्रति. संस्कृतदिनाघोषाणाम् अङ्कतया एर्णाकुलं सौत् चित्तूर् सेण्ट् मेरीस् विद्यालये अक्षरकन्दुकं नाम्ना पद्धति प्रारब्धा. संस्कृत अक्षराणि तथा क्रीडानियमाः च संयोजयित्वा छात्रेभ्यः विज्ञानप्रदं पद्धतिं सञ्चालयति. संस्कृत अक्षरमालायाः अक्षराणि, विश्वयूपस्य क्रीडानियमाः, प्रशस्तक्रीडकाः, प्राङ्गणानि च एकीकृत्य भित्तिपत्राणि विनिर्मितानि सन्ति. अक्षरमालायाः अक्षराणि उपयुज्य पादकन्दुकक्रीडासम्बन्धि नामानि प्रतीय सन्धि विनिर्मितिः. न इति अक्षराय नायकः, या अक्षराय कीर्ति इत्यर्थं प्राप्नुवन् यशस् इति अङ्कनं कृत्वा मलयाळे अङ्कलये च अर्थव्याप्तिः व्यक्तयति. प्रियक्रीडकैः मेस्सी, नेय्मर् तथा विश्वयूप च संस्कृत अक्षरे विन्यसिते साहचर्ये बालाः कुतूहलिनः सन्ति. विद्यालयस्य संस्कृत अध्यापकः अभिलाष टी प्रताप अस्ति. छात्रेभ्यः आकर्षकम् अक्षरमाला सज्जीकृतः. विद्यालयस्य प्रधान अध्यापकः जिबिन् जॉय् पद्धतिं समुद्घाटयत्. प्रगत-10 संस्कृतभाषां सामान्यजनेषु प्रसरणाय संस्कृतं समाजं प्रति इति पद्धत्या अङ्गतया अस्ति अक्षरमालां सृजत्. क्रीडाम पादकन्दुकं पठाम संस्कृतम् इति आशयप्रसारणेन क्रीडाद्वारा संस्कृतभाषायां बालेषु प्रसारयति पद्धतिरियं. कायिकरङ्गस्य उत्साहं, भाषापठनाय शक्तिं संवर्धयन् दृश्यानि संस्कृतप्रचरणाय श्रेष्ठा मातृका भवति. वार्तादलं जनम्. ആദ്യ മലയാളി ബഹിരാകാശയാത്രികः ഡോക്ടർ അനിൽ മേനോൻ ബഹിരാകാശനിലയം പ്രാപ്തः. ഒറ്റപ്പാലം സ്വദേശി ഡോക്ടർ അനിൽ അന്തർഭൂതസംഘस्य सोयूस् MS-29 ബഹിരാകാശപേടകം गतरात्रौ 6:11 अन्ताराष्ट्रबहिराकाशनिलयं डोकिङ्ग् अकरोत्. अद्य प्रातःकाले 1:30 अनिल मेनोन सहयात्रिकौ च अन्ताराष्ट्रबहिराकाशनिलयं प्रावेशयन्.
ഖസാഖ്സ്ഥാനെ ബൈക്കനോർ ബഹിരാകാശനിലയാത് ഗതരാത്രौ 17:08 സോയുസ് MS 29 പേടകം വിക്ഷിപ്തം. മലയാളി അനിൽ മേനോൻ, പോത്യർ ഡുബ്രോവ്, അന്ന കിക്നാദി ബഹിരാകാശയാത്രിकाः പേടगे दौत्याय प्रस्थिताः अभवन्. प्रथमतया बहिराकाशयात्रां कुर्वतः मलयाळी भवति डॉ. अनिल मेनोन. ഗതരാത്രौ കൃത്യം 11:11 ബഹിരാകാശപേടകം സോയുസ് MS 29 അന്താരാഷ്ട്ര ബഹിരാകാശനിലയെ ഡോക്കിംഗ് സമ്പന്നം. अद्य प्रातःकाले अनिल मेनोन अन्तर्भूतसङ्घम् अन्ताराष्ट्र बहिराकाशनिलयं प्रवेशयन् हैचिङ्ग् प्रवृत्तम्. त्रिहोरात्मकयात्रायाः परं लक्ष्यं प्राप्तसङ्घः 8 मासाः यावत् बहिराकाशनिलये अधिवसन्ति. मैक्रोग्राविटी प्रभृतिषु विषयेषु डॉ. अनिल मेनोन प्रयोगाः करिष्यन्ति. वार्तादलं जनम्. वार्ता संस्कृतमत्र सम्बध्यते. अग्रिमवार्ता संस्कृतं श्वः सायं 5:15. अधिकवार्तानां दृश्यानां कृते जनम् tv.com सन्दृश्यतां. शुभं भूयात्.